वंदे संस्कृतमातरम, वंदे संस्कृतमातरम। या सत्संस्कृति संप्रदाय जननी, या सर्वविद्या प्रसूः, या देशस्य जनस्य सर्ववचसां समैक्य प्रदानोद्यता, या वेदोपनिषत् पुराणचय सत्काव्यश्रिया राजते, सा भाषाद्युषदां सदा विजयताम् आचन्द्रतारारुणम्, आचन्द्रतारारुणम्। सा भाषाद्युषदां सदा विजयताम् आचन्द्रतारारुणम्। सर्वेभ्यः नमस्कारः। गृहबन्धदुर्दिनानि अपि एतानि सुदिनानि करोति अस्माकं संस्कृतभारती एतादृशकार्यक्रमैः। संस्कृतभारत्याः आन्ध्रप्रदेशशाखया ग्रथ्यमानायाम् अस्यां व्याख्यानमालायाम् अहम् अद्य पुष्पीभूतः अस्मि। अस्यां मालायां रत्नीभूतः अस्मि। मम भाग्यवशात् इदानीं मुखपुस्तक मित्रेभ्यः, विद्वत्तल्लयेभ्यः, रसज्ञशेखरेभ्यश्च सविनयं साधुवादान् समर्पयामि। संस्कृतभारत्याः प्रयोगः नूतनः मुखपुस्तकद्वारा संस्कृतवाङ्मयस्य परिचयः क्रियते। अस्माकं संस्कृतभारत्या अस्मिन् महायज्ञे अहमपि भागं स्वीकृत्य अद्य महाकवेः कविकुलगुरोः कालिदासस्य काव्यरत्नस्य मेघदूतस्य मेघदूतस्य परिचयं कर्तुम् अहम् उद्यतः अस्मि। कालिदासगिरां सारं कालिदासः सरस्वती चतुर्मुखोऽथवा साक्षात् विदुर्नान्ये तु मादृशाः इति मल्लिनाथसूरिः एव स्वयम् उक्तवान्। कालिदासगिरां सारं कालिदासः एव जानाति, अथवा साक्षात् सरस्वती देवी जानाति, चतुर्वदनः जानाति, तथा चेत् मादृशः साधारणः कथं ज्ञातुं शक्नोति। परन्तु संस्कृतभारत्याः आदेशं शिरसा धृत्वा अस्मिन् महायज्ञे भागं स्वीकरोमि। इदानीं कालिदासः इति नाम साहित्यजगति सदा सर्वैः जप्यमानं मन्त्ररूपं नाम। सर्वे अपि कालिदासः कालिदासः इति जपन्ति। महाकवयः कवित्वरचनायां निक्षिप्तपादाः नूतनकवयः अपि कालिदासं गुरुत्वेन स्वीकृत्य कालिदासम् अनुसृत्य काव्यरचनां कुर्वन्तः सन्ति। प्राचीनकालात् प्रभृति अद्य प्राचीनकालतः अद्य प्रभृति कालिदासस्य एषः प्रभावः प्रचलति। कालिदासः महोज्ज्वलः कविः। अस्माकं भाग्यवशात् राष्ट्रीयकविः, अन्तर्जातीयकविः कालिदासः। कालिदासस्य काव्यरत्नानां मध्ये मेघदूतमहाकाव्यम् अत्यद्भुतं। तस्य प्रभावः असाधारणः।
राजशेखरः आलङ्कारिकः काव्यमीमांसायाम् उक्तवान् एकं श्लोकम् अस्मिन् सन्दर्भे तत् स्मर्तव्यम्। एकस्य तिष्ठति कवेर्गृह एव काव्यम् अन्यस्य गच्छति सुहृद्भवनानि यावत् न्यस्याविदग्धवदनेषु पदानि शश्वत् कस्यापि संचरति विश्वकुतूहलीव। एकस्य कवेः काव्यं तस्य गृहे एव तिष्ठति, अर्थात् कस्यचन कवेः काव्यं तस्य कवेः गृहे एव तिष्ठति, सः एव पठति तत् काव्यम्, अन्ये जनाः सहृदयाः न पठन्ति। तावान् एव प्रभावः तस्य काव्यस्य। अन्यस्य कवेः काव्यं मित्राणां गृहाणि गच्छति, अर्थात् केचन सहृदयाः तस्य कवेः काव्यं स्वीकुर्वन्ति, तत् काव्यास्वादनं कुर्वन्ति, श्लाघन्ति। परन्तु कस्यचन महाकवेः काव्यं तथा न भवति, तस्य स्थितेः तथा न भवति। तत् काव्यं विश्वकुतूहली इव, विश्वसञ्चरण कुतूहलात् इव तत् काव्यं सर्वेषां पण्डितानां गृहाणि गत्वा तेषां गृहेषु पदानि विन्यस्य सञ्चरति, विश्वाटनं करोति, विश्वमहाकाव्यं भवति। तादृश महाकाव्यानाम् अग्रेसरः महाकविः कविगुरुः कालिदासः। तस्मात् एव कविः इत्युच्यते। कालिदासस्य नाम एव सर्वेषां मनस्सु स्फुरति। तस्य महाकवेः कालिदासस्य मेघदूत महाकाव्यं खण्डकाव्यम् अपि अखण्डं यशः काव्यजगति समपादयत्। खण्डकाव्यं नाम महाकाव्यस्य एकदेशानुसारि भवति इति लक्षणं, परन्तु खण्डकाव्यस्य मेघदूतस्य महाकाव्यत्वम् अपि प्रतिपादितवन्तः महान्तः विमर्शकाः। तत्र काव्यस्य निर्माणे कालिदासस्य प्रतिभातिशयः अनन्यसाधारणः। तस्मात् कारणात् काव्ये 21,000 श्लोकाः सन्त्यपि अस्य महाकाव्यत्वगौरवं काव्यजगति लब्धम्, तेन काव्येन प्राप्तम्। असंख्याकदूतकाव्यानाम् आविर्भावस्य मूलकारणं भवति मेघदूतकाव्यम्। हंसदूतम् इति, कीरदूतम् इति, शुकसन्देशः इति, वायुदूतं, चित्तदूतम् एवं बहोः कालात् अपि अद्यतनपर्यन्तं यत्र कुत्रापि वा यस्मिन् कस्मिन्नपि कोणे वा यः कोऽपि वा कविः दूतकाव्यानां रचनां कुर्वन्ति, कालिदासं स्मरन्ति, कालिदासस्य मेघदूतस्य स्फूर्त्या तादृशकाव्यानां निर्माणं कुर्वन्ति। तादृशः प्रभावः अस्ति मेघदूतकाव्यस्य। तेलुगुभाषायाम् आरुद्र इति कश्चन सुप्रसिद्धः कविः साहित्यविमर्शकः आसीत्। तस्य विमर्शः अत्र स्मर्तव्यः। कुतः चेत् तस्य
साहित्य विमर्शनं प्रामाणिकं विराजते। आकाशे मेघः यावान् समुन्नतः विश्वसाहित्ये मेघदूतकाव्यं तावत् समुन्नतं विलसति। श्लोके श्लोके वैविध्यभरित भावचित्राणि समर्पयति जगदेककाव्यम् इदम् इति आरुद्र नामकः विमर्शकः विख्यातकविः उक्तवान्। तत्सत्यं। श्लोके श्लोके या कापि वा नूतन रेखा अत्र दरीदृश्यते। प्रतिश्लोकं रसात्मक चमत्कारं तत्र समर्पयति। एवं महाकवेः कालिदासस्य खण्डकाव्यम् अपि मेघदूतं प्रपञ्चे अन्यासु भाषासु अपि अनूदितं सर्वैः अपि देशविदेशीय कविभिः साहित्यविमर्शकैः बुधतल्लजैः आमोदितं काव्यम् अनूदितम् एतत् काव्यम् अनेक दूतकाव्यानाम् एतादृश पाश्चात्यरीत्या गीतिकाव्यानां लिरिकल पोइट्री इति ते वदन्ति। गीतिकाव्यानां मार्गदर्शकं स्फूर्तिप्रदायी अभवत् भवति च भविष्यति च। 14 शताब्दे 1841 मध्ये प्रप्रथमतया मुद्रापितम् एतत्। ततः पूर्वम् एव विल्सन् महाशयेन आङ्ग्लभाषायाम् अनुदितं मेघदूतकाव्यम्। तदनन्तरकाले मैक्स् मुल्लर् महोदयः जर्मनी भाषायां, गेरिनाट् महाशयः फ्रेञ्च् भाषायां च अनुदितवन्तौ। एवम् एव काव्यम् इदं प्रपञ्चभाषासु सविलासं पदं निचिक्षेप, तत्र सन्देहः नास्ति। प्रपञ्चभाषा सर्वासु अपि एतादृश मेघदूतकाव्यस्य मूलकथा कल्पितं वा एतदपि विचारणीयम्। एतदाश्चर्यकरं। कुतः इति चेत् मेघदूतस्य मूलकथा अस्ति, न तु कल्पितकथा, परन्तु मूलकथायाः नूतनां शोभाम् आदाय स्वप्रतिभातिशयेन स्वकल्पना चातुर्येण मेघदूतकाव्यस्य निर्माणं कृतवान् कालिदासः। लोकोत्तर रीत्या कल्पनाम् अपि कृतवान्। मेघदूतस्य मूलकथा ब्रह्मवैवर्तपुराणे दृश्यते। तत्रापि आध्यात्मिक परमार्थम् अपि स्वीकृत्य मूलकथायाः शोभां कल्पितवान् एषः महाकविः। कुतः चेत् ब्रह्मवैवर्तपुराणे आषाढकृष्ण एकादशी माहात्म्य वर्णन संदर्भे काचन कथा प्रस्तुता। तत्र यक्षराजस्य अनुचरः कश्चन आसीत्, तस्य नाम हेममाली। हेममाली नामकः सः यक्षः आत्मनः नियोगस्य विषये अपराधं कृत्वा प्रभुना शप्तः मर्त्यलोके पपात। शापानुभवकालः संवत्सरमितः। सः योगिनी नामिकायाः आषाढकृष्ण एकादश्याः व्रतं चरित्वा शापमुक्तः अभवत्। पुनः अलकापुरी प्रापत्। एषा कथा तत्र आषाढकृष्ण एकादशी माहात्म्य वर्णनपरा लभ्यते। एतां कथां काव्यानुगुणं प्रकल्प्य लोकोत्तर प्रतिभावशीन अचेतनं मेघं दूतं कृत्वा विप्रलम्भस्य केतनं कृत्वा रसनिकेतनं महोज्ज्वलं काव्यं सृष्टवान् महाकविः कालिदासः। परिवर्तनं विना पुराण प्रसिद्ध कथायाः एव वर्णनेन कवेः कः लाभः? लाभः न भवति। सचेतसाम् अपि तत्र
आनन्दातिशयः न भवति। तत्र परिवर्तनम् आवश्यकम्। न हि कवेः इतिवृत्तमात्रेण आत्मलाभः, इतिहासादेरेव तत्सिद्धेः इति आनन्दवर्धनाचार्याणां वचनम् अत्र स्मर्तव्यम्। इतिवृत्तमात्रेण एव कवेः लाभः न भवति, परन्तु मूलकथायाः इतिवृत्तस्य परिवर्तनं कृत्वा रसानुकूलतया कल्पनां कृत्वा सचेतसां मनांसि आवर्जयेत् कविः। तत्र परिवर्तनं विना वर्णनम् एव यदि कविः करोति चेत् तत् इतिहासादि वाङ्मये एव सिद्ध्यति खलु। काव्येन को लाभः भवति, काव्येन किं प्रयोजनं भवति? तस्मात् ध्वनिमार्ग प्रवर्तकस्य आनन्दवर्धनाचार्यस्य रम्यं पन्थानम् आश्रित्य अपि कालिदासस्य विषये मेघदूतकाव्यकल्पना विषये एषः चमत्कारः सर्वैः विद्वद्भिः सचेतोभिः आस्वाद्यते। कुतः इत्येत् मूलकथायाः परिवर्तनं कृतं। तत्र मेघस्य दूतत्वचित्रणे परमार्थः किम्? परमार्थः तत्र अस्ति। कुतः इत्येत् तत्र आश्चर्यकरं विषयं प्रस्तोतुम् अहं शक्नोमि। मेघः दूतः भवितुम् अर्हति वा? स्यात् सन्देशहरो दूतः इति तत्र निघण्टुवचनम्, अमरकोशवचनम्। दूतः नाम सन्देशहरः। तादृशः दूतः त्रिविधः भवति। एकः निःसृष्टार्थः, अन्यः मितार्थः, तृतीयः सन्देशहारकः इति। निःसृष्टार्थः दूतः नाम उभयोः अपि भावं स्वीकृत्य यः स्वयम् उत्तरं वदति सः निःसृष्टार्थः। यथा हनुमान् रामायणे, महाभारते श्रीकृष्णः। अपरः दूतः मितभाषी, मितार्थः। मितार्थभाषी कार्यस्य सिद्धिकारी मितार्थकः इति। अर्थात् मितम् एव वदति परन्तु कार्यं साधयति सः मितार्थकः दूतः भवति। यथा शाकुन्तले मेनकायाः दूती मिश्रकोशी, सा दूती मितार्थभाषिणी। तृतीयः दूतः यावत् भाषितं सन्देशं हरति सः सन्देशहारकः। अत्र मेघः त्रिषु अपि दूतभेदेषु न अन्तर्भवति। कुतः? त्रिषु भेदेषु अपि मेघः न अन्तर्भवति। मेघदूत खलु काव्यस्य नाम। मेघः एव दूतः, मेघदूतः। मेघदूतः यत्र वर्ण्यते तत् काव्यं मेघदूतम्। अर्थात् अस्मिन् काव्ये मेघः दूतः भवति, परन्तु त्रिविधेषु निःसृष्टार्थ, मितार्थ, सन्देशहारक भेदेषु दूतेषु न अन्तर्भवति मेघः। कुतः? मेघः अचेतनः। एषः भावं स्वीकर्तुं वा तत् स्वयं वक्तुं वा न शक्नोति। कार्यस्य सिद्धये प्रवर्तितुम् अपि न शक्नोति। सन्देशहरणे तस्य पटुत्वं नास्ति। तादृशं मेघं दूतं कृत्वा यक्षः स्वप्रियायै सन्देशं प्रेषयितुं मतिं चकार। एषा
अपूर्वा असाधारणी कल्पना कालिदासस्य। अत्र किम् उत्तरं वदति महाकविः? वदति महाकविः कालिदासः स्वकाव्ये यत्र यत्र सचेतसां संदेहः जायते इति भावयति तत्र समुचितं समीचीनम् अत्यद्भुतं समाधानं करोति। कुमारसम्भवकाव्ये तत्र हिमालयस्य कथं सन्तानः इति चेत् अस्त्युत्तरस्यां दिशि देवतात्मा इति वदति। देवतास्वरूपत्वात् सर्वमपि सिद्ध्यति। कालिदासस्य कवितायाम् एतादृशप्रभावः अस्ति। अत्रापि मेघस्य दूतत्वकल्पनायां कालिदासस्य उत्तरं मनोहरम्। स्वकल्पनाम् अद्भुततया समर्थयामास कालिदासः। धूमज्योतिस्सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्धा क्व पटुकर्णैः प्राणिभिः प्रापणीयाः इत्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु। मेघः कीदृशः? धूमज्योतिस्सलिलमरुतां सन्निपातः समूहरूपः मेघः। धूमस्य, ज्योतिषः, सलिलस्य, मरुतः एतेषां सर्वेषाम् अपि समूहरूपः मेघः। तादृशस्य मेघस्य सन्देशहरणे पटुत्वं कुतः भवति? सन्देशाः पटुकर्णैः समर्थेन्द्रियैः प्राणिभिः प्रापणीयाः सन्देशाः, परन्तु मेघः तादृशः न भवति। एतत् न भावयति मनसि यक्षः। कुतः इति चेत् सः विरहार्तः, कामार्तः। कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु। तस्य तादृशी स्थितिः तदा वर्तते, अवर्तत तदा अवर्तत तस्य तादृशी स्थितिः। विरहि जनाः स्वभावतः दीनाः भवन्ति। तेषां चेतना चेतन विवेकः नश्यति। तस्मादेव यक्षः सन्निहितं मेघं स्वसन्देशं हर्तुं याचितवान्। एतत् उत्तरं श्रुत्वा सचेतसः तृप्यन्ति वा? परन्तु तावता न तृप्यन्ति सचेतसः। मेघस्य प्रणयसन्देशहरत्वकल्पनायाः अनल्पं चमत्कारं प्रतीयमानं स्वीकृत्य परितोषं प्राप्नुवन्ति। सः यक्षः, परन्तु तस्य पर्यायपदेन गुह्यकः इति प्रयुक्तवान् कालिदासः। सः परमार्थं जानाति, गुह्यकः रहस्यं जानाति। कम् आश्रित्य स्वशापविमोचनं प्राप्तुं शक्नोति सः इति सः जानाति। तस्मात् कालिदासः अपि कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु इति उक्त्वा समर्थनं कृतवान्। परन्तु प्रतीयमानः चमत्कारः अन्यः अस्ति। तत्र महाकवेः भावनायां मेघः परमात्मनः प्रतीकः। अचेतनः भवतु नाम मेघः, परन्तु महाकवेः भावनायां मेघः परमात्मनः प्रतीकः।
उपनिषदा वर्णितं मेघस्य महत्त्वं सृष्टिक्रमनिर्वहणे। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः, आकाशात् वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी। तस्मात् समस्त पार्थिव जगदुत्पत्तेः कारणं जलम् एव। समुद्र, नदी, वापी, कूप, तटाक आदि सर्वविध जलाशयेभ्यः सूर्यरश्मिभिः स्वीकृतं जलम् अंतरिक्षमण्डले बाष्परूपेण मेघे एकत्रितं भवति। वर्षर्तौ तज्जलं मेघद्वारा भूमिम् आगच्छति। तेन औषधि अन्नादिकम् उत्पद्यते। तेन जीवाः जीवन्ति। एवं मेघस्य महत्त्वं ज्ञातव्यम्। ततः यक्षः मेघं विश्वकर्तुः विराट् स्वरूपाङ्गत्वेन भावयित्वा स्वीयवेदनां निवेदितवान्। जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः इति उक्तवान्। तस्मात् एव मेघः परमात्मनः प्रतीकरूपेण वर्णितः। महाकवेः भावनायां मेघः परमात्मनः प्रतीकः एव। तस्मात् मेघस्य दूतत्वेन तत्र वर्णनम् अत्यन्त चमत्कारजनकं, परमार्थदायकम्, आध्यात्मिक साधनायां यक्षस्य, न केवलं यक्षस्य परन्तु सर्वेषाम् अपि जनानां मेघदूतः यत् वर्णितं तदनुसृत्य गन्तव्यम् इति महाकवेः कालिदासस्य सन्देशः। कालिदासस्य काव्येषु सर्वत्र प्रयोजनं केवलं रसजगद्विहारः एव न भवति, परन्तु भारतीयसंस्कृतेः, भारतदेशस्य अखण्डता, भारतीयानां सनातन धर्मस्य संप्रदायस्य परिशुद्धिः इत्येवमादिकं प्रतिपाद्यते कविना सर्वत्र, काव्येषु, नाटकेषु। मेघदूत काव्यं विप्रलम्भ शृंगार प्रधानं काव्यं, परन्तु तस्मिन्नेव संदर्भे शृंगारात्मक काव्य निर्माण आशयेन एतत् काव्यं महाकविः न कृतवान्। तदनुसृत्य तद्वारा पाठकानां, सचेतसां, सहृदयशेखराणां मनस्सु अखंड सुंदर भारत देश संदर्शन अभिलाषं बीजीकर्तुं, अखंड सुंदर भारत देशं, भारत देशः मया द्रष्टव्यः इति महाकविना उद्दिष्टम्। रामगिरितः अलकापुरी पर्यन्तं यात्रां कृत्वा धन्याः भवन्तु इति बोधितवान्। तस्मात् एव रामगिरि आश्रम पादतः, आश्रम प्रान्ततः मेघस्य यात्रां प्रारभ्य अलका नगरी पर्यन्तम् एवं
त्वया कर्तव्यम् एवं त्वया गन्तव्यम् इति निर्दिष्टवान् यक्षः। कुतः इत्येत् रामपदाङ्कितः रामगिरिः, ततः आरभ्य कैलासद्वारा अलक्ष्यस्य वचनेन कविः सन्देशं दत्तवान्। रामगिरिः रामपादाङ्कितः, रामगिरिः आश्रमेषु सः चरति। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः, शापेनास्तङ्गमित महिमा वर्षभोग्येन भर्तुः। यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु, स्निग्धच्छायातरुषु वसतिं रामगिर्याश्रमेषु। कश्चित् यक्षः अस्तङ्गमितमहिमा, शब्दः सः अस्तङ्गमितमहिमा रामगिरि आश्रमेषु वसतिं चक्रे। काव्य प्रारंभे एव रामगिरिः दर्शितः कविना। राम श्रीरामचंद्र चरणांकितः रामगिरिः। श्रीराम पदपङ्कजम् आश्रयस्व। देवभूमिभूत भारतदेशे नदी क्षेत्र संदर्शनेन परमेश्वर सन्निधानं प्राप्नुयात् इति सन्देशं कृतवान्। रामगिरि आम्रकूट विंध्य नीलगिरि देवगिरि हिमालय क्रौंच कैलास पर्वताः कविना काव्ये वर्णिताः। रेवा वेत्रवती निर्विंध्या सिप्रा गंधवती गंभीरा चर्मण्वती सरस्वती जाह्नवी यमुना मानस सरोवराः वर्णिताः। नदी नदाः वर्णिताः। दशार्ण विदिशा उज्जयिनी दशपुरा ब्रह्मावत् प्रदेशाः विविध नगराणि वर्णितानि मेघदूत काव्ये महाकविना कालिदासेन। भारतदेशे ये तीर्थाः सन्ति, पवित्राः तीर्थाः, ये जनान् सर्वान् अपि पावनान् कर्तुं शक्नुवन्ति ये तीर्थाः, तान् तीर्थान् सः वर्णितवान्। ये पर्वताः सन्ति महापुरुषैः यतिवरैः चरणाङ्किताः, तेषां चरणनिक्षेपेण पवित्रीकृताः ये पर्वताः सन्ति, तान् महाकविः वर्णितवान्। उज्जयिनी इत्यादि नगराण्यपि सः वर्णितवान्। एवम् अखण्ड भारतदेशस्य सौन्दर्यं माधुर्यं पवित्रतां च सः उक्तवान्। काव्यस्य प्रयोजनं केवलं रसजगद्विहारः, परन्तु राष्ट्रीयभावनायाः उद्बोधनं यद् भवति तत् परमाशयः कालिदासस्य महाकवेः। तस्मात् एव कालिदासस्य काव्येषु भारतमातुः अत्यद्भुत सौन्दर्यम्, अत्यद्भुतं पावित्र्यम् अत्र विराट् स्वरूपेण अस्मान् बोधयति, अस्मान् आश्चर्यचकितान् करोति। कालिदासस्य राष्ट्रीय भावनायाः उद्बोधकं वाक्यं पश्यन्तु। श्लोके एव सः उक्तवान्, यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु। रामगिरि आश्रमाः कीदृशाः? रामगिरि आश्रमः नाम चित्रकूटं, राम्टेक् इति इदानीं वदन्ति। ते आश्रमाः कीदृशाः?
जनकतनया स्नान पुण्योदकेषु जनकतनया स्नान पुण्योदकाः ते आश्रमाः। जानक्याः सीतायाः स्नानेन पुण्योदकं तत्र जातं। रामगिरि आश्रमेषु यानि सरांसि वर्तन्ते तानि सर्वाण्यपि सीतायाः स्नानेन पवित्रीकृतानि। तादृशेषु आश्रमेषु सः चरित्वा मेघं दृष्टवान्। प्रारम्भे एव भारतदेशे पतिव्रतानां महत्वपूर्णताम् उद्घोषितवान् महाकविः कालिदासः। भारतदेशस्य संकेतः कः इति यः पृच्छति, लोके भारतदेशस्य संकेतं पृच्छति चेत् सर्वे अपि वदन्ति यत्र पतिव्रताः सन्ति स एव भारतदेशः इति। अर्थात् भारतदेशस्य महत्वपूर्णेषु अंशेषु पतिव्रतानां महत्वपूर्णत्वं प्राधान्यं वहति। तस्मात् कालिदासः भारतदेशस्य महत्वं बोधयितुं प्रथमश्लोके एव जनकतनया स्नान पुण्योदकेषु इति उक्तवान्। यक्षस्य शाप विमोचनात् पूर्वं मेघ संदेश हरण संदर्भे, मेघ संदेश प्रक्षेपण संदर्भे रामगिरी आश्रम वसतिम् अपि वर्णितवान् कालिदासः। एवं भारतदेशस्य श्रीरामचन्द्र भक्ति परत्वं, सीतादि पतिव्रतानां महत्वपूर्णत्वम् अत्र निक्षिप्तम्। एतत् एव अस्मिन् काव्ये कालिदासस्य अत्यद्भुत वर्णनं दृश्यते। रामगिरि आश्रमेषु सः प्रारम्भं कृतवान्। कालिदासस्य राष्ट्रीय भावनायाः प्रबलं साक्ष्यं वदति तस्य वचनं, स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां शेषैः पुण्यैः हृतमिव दिवः कान्तिमत्खण्डमेकम् इत्येतद्वचनम् अत्यद्भुतम्। कुतः इत्येत् उज्जयिनी वर्णन संदर्भे कालिदासस्य मनः परवशं भूत्वा उज्जयिनी नगरं स्वर्गतुल्यं वर्णितवान्। स्वर्गतुल्यं न, स्वर्गः एव, स्वर्गतुल्यं न, उज्जयिनी नगरं स्वर्गः एव इति उक्तवान्। उज्जयिनी कीदृशी? स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां शेषैः पुण्यैः हृतमिव दिवः कान्तिमत्खण्डमेकम्। हे मेघा, उज्जयिनी नगरं गत्वा तत्रतः पुरः गच्छतु भवान् इति सः सन्दिष्टवान् यक्षः। तत्र उज्जयिनी नगर्यां प्रेम ववर्ष यक्षः। तस्मात् एव सहृदयाः कालिदासस्य जन्मस्थानम् उज्जयिनी नगरम् इति वदन्ति। तस्मात् एव उज्जयिनी नगरे कालिदास जयंती समारोहः अपि 55-उत्तर-90 वत्सरे 1955 मध्ये
शंकरदयाळ शर्मा महोदयैः कालिदास जयंती समारोहः आरब्धः। कुतः चेत् मेघसन्देश काव्ये उज्जयिनी नगरस्य वर्णनम् अत्यद्भुततया दृश्यते। तत्र सः उज्जयिनी नगरं स्वर्गः इति वर्णितवान्। कथं? स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां। मर्त्याः स्वर्गं गच्छन्ति, यावत् तेषां पुण्यं भवति तावत् स्वर्गे वसन्ति। स्वल्पीभूते पुण्ये क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्युक्तरीत्या ते भूलोकम् आगच्छन्ति। तस्मिन् समये स्वल्पीभूते स्वपुण्ये ते मर्त्याः स्वर्गात् कान्तिमत् स्वर्गखण्डं स्वीकृत्य शिष्टैः स्वपुण्यैः कृत्वा तत्र स्वर्गखण्डं स्वीकृत्य भूलोकम् आगत्य उज्जयिनी नगरवासिनः भवन्ति। एवं पुण्यात्मभिः स्वर्गम् एव आनीय उज्जयिनी नगर निर्माणं कृतम् इति तदर्थात् उज्जयिनी नगरं स्वर्गः एव, न तु स्वर्गेण तुल्यं भवति इति कालिदासस्य आशयः। तस्मात् कालिदासस्य आत्मा, कवितात्मा, कालिदासस्य काव्यस्य आत्मा भारतीय संस्कृतिः, भारत देशे अचञ्चलं प्रेम, देशभक्तिः। भारत देशे हिमालयस्य नाम, उज्जयिनी इत्यादि नगरीणां नामानि कालिदासस्य काव्येषु अत्यंत प्राधान्यं वहन्ति। ऋषीणाम् आश्रमाः एवं मेघदूत काव्ये भारतदेशे ये भवन्ति पवित्र प्रदेशाः तान् सर्वान् अपि सः प्रेम्णा वर्णितवान्। रामगिरेः उत्तर दिशां तत्र यात्रां प्रारभस्व इति यक्षः मेघं प्रति उक्तवान्। तत्र आम्रकूटपर्वतः अस्ति, अमरकण्टक इति इदानीन्तन नाम, नर्मदा नद्याः जन्मस्थानम् एतत्। 98 पाद मित उन्नत्य सः आम्रकूटपर्वतः अस्ति, नर्मदायाः जन्मस्थानं। तत्र गत्वा तत्रतः विन्ध्यपादं गत्वा अनन्तरं विन्ध्यपाद प्रदेशे तत्र विहारं कृत्वा तदनन्तरं वेत्रवती नदीं, विदिशानगरं, भिल्सा, एवं गत्वा विदिशातः वक्रः पन्था यदपि भवतः तत्रतः वक्रः पन्थः भवति, तथापि उज्जयिनी नगरं गत्वा तत्र प्राप्यावन्तीन् उदयनकथा कोविदग्रामवृद्धान्। तत्र नगरे उदयनस्य वत्सराजस्य कथान् वृद्धाः स्वबालकानां कृते कथयन्ति। ताः कथाः श्रुत्वा पुरः गच्छतु भवान्। तत्र शिप्रा नदी प्रवहति। शिप्रावातः प्रियतमैव प्रार्थना चाटुकारः। तत्र शिप्रावातः, शिप्रावायुः अत्यन्त स्फूर्तिं प्रददाति भवति। तां शिप्रा नदीं भवान् पश्यतु। एवं मार्गं उक्त्वा प्रथमस्ति
अलकानगरं प्रविशतु भवान्। अलकानगरवर्णने भारतदेशे अत्यन्त सौन्दर्यं यथा वर्तते तत्सर्वम् अपि राशीकृतम् इव तत्र वर्णितवान्। तत्र कालिदासमहाकविः यक्षस्य शापपरिणितः कालः चतुर्मासावधिकः उक्तवान्। तदपि आषाढमासात् आरभ्य कार्तिकशुद्ध एकादशी पर्यन्तम् उक्तवान्। भारतदेशे चातुर्मास्य दीक्षा या वर्तते तद्दीक्षा कालः एव उक्तवान्। तस्मात् यक्षस्य शाप विमोचनम् अपि तात्विकचिन्तनेन आध्यात्मिक मार्गे साधनेन भवितव्यम् इति सर्वेषामपि मानवानां कृते सन्देशः इव सः वर्णितवान् कालिदासः। तस्मात् तद्वर्णन सन्दर्भे एव अलकानगरे स्वप्रियां प्रति मम शाप अंतकालः कार्तिकशुद्ध एकादशी भवति। तदा श्रीमहाविष्णुः शयनात् उत्थास्यति। शापान्तो मे शयना शापान्तो मे भुजगशयनादुत्थिते शरङ्गपाणौ शेषान्मासान् गमय चतुरो लोचने मीलयित्वा पश्चादावां विरहगणितं तं तमात्माभिलाषं निर्वेक्ष्यावह परिणतशरच्चन्द्रिकासु क्षपासु। मेघद्वारा स यक्षः सन्देशं प्रेषितवान्। मम शापस्य अंतकालः कदा भविष्यति चेत् शापान्तो मे भुजगशयनादुत्थिते शारङ्गपाणौ। श्रीमहाविष्णुः भुजगशयनात् यदा उत्थितः भविष्यति तस्मिन् काले मम शापस्य अंतकालः अर्थात् कार्तिकशुद्ध एकादशी उत्थान एकादशी इति वदन्ति। तदा मम शापस्य अंतकालः। शेषान् मासान् गमय प्रिये, शेषान् मासान् गमय, चतुरः मासान् गमय, लोचने मीलयित्वा। तदनु परिणतशरचन्द्रिकासु निशासु निर्वेक्ष्यावः, आवां निर्वेक्ष्यावः इति। कार्तिकशुद्ध एकादशी स्वस्य शापस्य अंतकालं सः निर्दिष्टवान् यक्षः। कालिदासः यक्षद्वारा शापान्तकालं कार्तिकशुद्ध एकादशीं उक्तवान्। तस्मात् केचन बुधतल्लजाः कालिदासस्य जन्मसमयं जन्मतिथिः कार्तिकशुद्ध एकादशी भवतु। कार्तिकशुद्ध एकादश्यां कालिदासस्य अत्यंत आदरः अस्ति। तस्मात् एव स्वीय काव्ये यक्षद्वारा तस्यां तिथौ स्वीयं प्रेम प्रकटितवान्। तस्मात् कालिदासस्य जन्मतिथिं कार्तिकशुद्ध एकादशीं निश्चित्य प्रतिवर्षं कार्तिकशुद्ध एकादश्यां कालिदास जयंती समारोहं कुर्वन्तु इति ज्येष्ठाः 55-उत्तर-900तम संवत्सरे निश्चित्य ततः प्रभृति भारतदेशे
उज्जयिनी इत्यादि प्रान्तेषु कालिदासजयन्ती समारोहं कुर्वन्ति। एवं कालिदासस्य जीवनविषये अपि कांश्चन अंशान् प्रधानान् अंशान् व्यक्तीकरोति एतत् महाकाव्यं मेघदूतकाव्यम्। अस्य मेघदूतकाव्यस्य स्फूर्तिप्रदाता वाल्मीकिः महर्षिः एव। कुतः इति चेत् यथा हनुमान् सीतायाः समीपं गत्वा श्रीरामचन्द्रस्य सन्देशं यथा श्रावितवान्, तत् श्रुत्वा जानकी माता यथा दुःखस्य उपशमनं प्राप्तवती, तद्वत् अत्रापि एवं एव यक्षः स्वप्रियायै सन्देशं प्रेषयित्वा मेघद्वारा तस्याः दुःखस्य उपशमनं कर्तुं प्रेरितवान्। तदेव उक्तवान् कालिदासः वाल्मीकिमार्गानुसारी कविः, मधुमयफणितीनां मार्गदर्शी महर्षिः इति कालिदासस्य प्रशंसावाक्यं। भोजमहाराजः चम्पूरामायणे उक्तवान्, वाल्मीकिमहर्षिं प्रस्तुतवान्, मधुमयफणितीनां मार्गदर्शी महर्षिः इति। तस्मात् दूतकाव्यानां सर्वेषाम् अपि मार्गदर्शकं कालिदासस्य मेघदूतकाव्यं। तत्रापि मेघदूतकाव्य रचनायाः स्फूर्तिं वाल्मीकिः दत्तवान्। इत्याख्याते पवनतनयं मैथिलीवोन्मुखी सा, त्वाम् उत्कण्ठोच्छ्वसितहृदया वीक्ष्य सम्भाव्य चैव, श्रोष्यत्यस्मात् परमवहिता सौम्य सीमन्तिनीनाम्, कान्तोदन्तः सुहृदुपनतः सङ्गमात् किञ्चिदूनः। एवम् उक्तवान्, इत्याख्याते पवनतनयं मैथिली उन्मुखी सा। मम प्रिया अलकानगरी यथा सीतादेवी पवनतनयम् उन्मुखी मुखं तत्र उन्नमय्य यथा वीक्षितवती, उत्कण्ठोच्छ्वसितहृदया वीक्ष्य यथा जानकी तत्र आनन्दं प्राप्तवती, हनुमतः सन्देशं श्रुतवती, तथा एव भवतः सन्देशं मया प्रेषितं भवद्वचनं सन्देशरूपं मम प्रिया अपि श्रोष्यति, सन्देहः नास्ति इत्युक्त्वा कालिदासः स्वमेघसन्देशकाव्यरचनायाः वाल्मीकिमहर्षिः एव मार्गदर्शकः इति उक्तवान्। कालिदासस्य मेघदूतमहाकाव्यं, मेघदूतकाव्यस्य गरिमा महिमा अत्यद्भुतः। अत्र समयः परिमितः समयः, तस्मात् कालिदासस्य काव्यगौरवं, कालिदासस्य काव्यमाधुर्यं विशदीकर्तुम् अहम् अस्मिन् परिमितसमये नालं। तस्मात् कालिदासस्य महाकवेः उत्कृष्टस्य मेघदूतकाव्यस्य माधुर्यं तेन उद्बोधितं मेघदूतकाव्यद्वारा राष्ट्रीयभाव गाम्भीर्यं तत्सर्वम् अपि वयं सर्वे मनसि निधाय देशभक्ताः भवेम,
अपि च कालिदासस्य मार्गे भारतीयसंस्कृतिपरसाहित्यं निर्माणं कर्तुम् उद्युक्ताः भवेम इति अहं सविनयं निवेद्य विरमामि। ओम शांति शांति शांति।